श्रीनारायण सूक्तम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वदपरमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्त्वविश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययगुं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतीकासगं हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्यां तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं बत्या कोशसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतो मुखः सोऽघ्रवुग्विभजं तिष्ठन्नाहारमजरः कविः तीर्यगोध्वमदशायीरश्मयस्तस्य सन्तता संतापयस्ति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखानीयोऽध्याव्यवस्थितः नीलतो यधमध्यस्थ विद्युर्लेखेन भास्वर नीवारशूकवत्तन्वी पीताभास्यत्यनुपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिश्चेन्द्रः सोऽक्षरः परमस्वराट् ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वगुं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरो।